ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयनियाणम् ॐ नमो उवच्छायाणम् नमो लोय सभसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं पढमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयनियाणम् ॐ नमो उवच्छायाणम् नमो लोय सभसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं पढमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयनियाणम् ॐ नमो उवच्छायाणम् नमो लोय सभसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं पढमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयनियाणम् ॐ नमो उवच्छायाणम् नमो लोय सभसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं पढमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयनियाणम् ॐ नमो उवच्छायाणम् नमो लोय सभसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं पढमं ह वै मङ्गलम्।